शुभं कुरुत्वं कल्याणम् आरोग्यं धनसंपदः शुभं कुरुत्वं कल्याणम् आरोग्यं धनसंपदः शत्रुबुद्देविनाशाय दीपज्योति नमोस्तु ते दीपज्योते नमोस्तु ते शुभं कुरुत्वं कल्याणम् आरोग्यं दनसंपदः शुभं कुरुत्वं कल्याणम् आरोग्यं दीपज्योति परब्रह्म दीपज्योतिर्जनार्दनः दीपज्योतिर्परब्रह्म दीपं ज्योतिर्जनार्दनः ीपार मे पापम् सन्ध्यादीपनमोऽस्तु ते शुभं कुरुत्वं कल्याणम् आरोग्यं दनसंपदः शुभं कुरुत्वं कल्याणम् आरोग्यं दनसंपदः शत्रुबुद्देविनाशाय दीपज्योते नमोस्तु ते दीपज्योते नमोस्तु ते शुभं गुरुत्वं कल्याणम् आरोग्यं दनसंपदः शुभं गुरुत्वं कल्याणम् आरोग्यं दनसंपदः वो दीपब्रह्मरूपस्वं ज्योतिषां प्रभुरौ ययः वो दीपब्रह्मरूपस्वं ज्योतिषां प्रभुरौ ययः आरोग्यं देहि पुत्राञ्च यहि स्वच्छं हि ते सदा शुभं कुरुत्वं कल्याणम् आरोग्यं दनसम्पदः शुभं कुरुत्वं कल्याणम् आरोग्यं दनसंपदः शत्रुबुद्धिविनाशाय दीपज्योते नमोस्तु ते दीपज्योते नमोस्तु ते शुभं कुरुत्वं कल्याणम् आरोग्यं दनसंपदः शुभं कुरुत्वं कल्याणम् आरोग्यं दनसंपदः द्रवेरस्तं समानाभ्या द्यावत् सूर्योदयो भवेत् द्रवेरस्तं समानाभ्या द्यावत् सूर्योदयो भवेत् यस्य दृष्टि दीप तस्य नास्ति दरिद्रता शुभं कुरुत्वं कल्याणम् आरोग्यं धनसम्पदः शुभं कुरुत्वं कल्याणम्